कविनगिरिकन्ये तुलयितुम् कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रकृतयः यदा लोकौ सुख्यात् अमरललना यान्ति मनसा तपोभिदृष्पापाम् अपि गिरिससायुज्य पदवीम् नरं वर्षीयांसम् नयनविलसम् नर्मसुजडम् तवापाङ्गालोके पतितमनुधावन्ति शतसः गलद्वेणीबन्धा कुचकलसविकसतिशया हठात् कृत्यत्काञ्च्यो विगलितदुकूलायुवतयः क्षितौ षट्पञ्चाशत् विषमधिकपञ्चाशदुदके हुतासे द्वाषष्टि चतुरधिकपञ्चाशदनिले विविद्विषत्स्रंसा मनसि च चतुष्षष्टिरिति मयूखास्तेषामप्युपरि तव पादाम्बुजयुगम् शरज्योत्स्नासुद्धाम् शशियुतजटाजूटमकुटाम् परस्त्रासत्राणा स्फटिकघटिका पुस्तककराम् सकृन्नत्वा नत्वा कथमिव सखाम् सन्निधते मधुक्षीरद्राक्षा मधुरि मधुरीणाम् पणितयः कवीन्द्राणां चेतः कमलवनबालासपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवति विरिञ्चि प्रेयस्या करुणतर शृङ्गारलहरी गभीराभिर्वाग्भिः विघटति सतां रञ्जनममी सवित्रीभिर्वाचा शशिमणिशिलाभङ्गरुचिभिः रसिन्याधाभिस्त्वां सह जननि सञ्चिन्तयति यः सहर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणि श्रीसरणिभिः दिवं सर्वामुर्वीम् अरुणिमणिमग्ना स्मरितयः भवत्यस्य त्रस्या वनहरिणशालीननयना सहोर्वस्यावस्या कति कति न गीर्वाणगाली मुखं बिन्दुं कृत्वा कुचयुगमदस्तस्य ददतो हरार्धं ध्यायेद्यो हरमहिषिते मन्मथकलाम् ससत्य संक्षोभं नयति वनिता नित्यति लघु त्रिलोकीमप्यासु भ्रमयति रवीन्दुस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसम् हृदि त्वामादत्ते हिमकरशिलामूर्तिमिव यः ससर्पाणां तत्त्वं शमयति शकुन्ताधिप इव ज्वरपृष्ठान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनसि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलानां तव कलाम् महापद्माटव्या मृदितमलमायेन मनसा महन्तः पश्यन्तो ददति परमाह्लादलहरीम् भवानि त्वं दासे
मयि नितर दृष्टिं सकरुणा इति स्तोतुं वाञ्छन् कलयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निज सायुज्य पदवीं मुकुन्द ब्रह्मेन्द्र पुटमपुटनीराजितपदाम् तया हृत्भावामं वपुरपरितृप्तेन मनसा शरीरार्धं शम्भोरपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनम् उचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जरस्तुते धाता हरिरवति रुद्रक्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वं सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्धूलतिकयोः प्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादो वहनमणिपीठस्य निकटे सीतादेते शस्त्रं मुकुलितकरोतं समकुटः विरिञ्चे पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनासो भजति धनतो याति निधनम् वितन्त्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति पतिरसौ जपो जल्पशिल्पं सकलमपि मुद्रा विरचना गतिप्रादक्षिण्या रमणमसनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्याया तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्या प्रतिभयजरा मृत्युहरिणीम् विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यक्ष्वेणं कबलितवदः कालकलना न सिंहो सन्मूलम् तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरहैककमितः कठोरे कोटीरे सलसि जहि जम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहो भूतामिहि ऋणिभिरणिमाध्याभिरभितो निषेवे नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्या विनयन समृद्धिं तृणयतो महासंवर्ताग्नि विरचयति नीराजन विधिम् चतुष्टश्चातन्त्रैः सकलमभिसंस्थाय भुवनम् सिद्धि प्रसवपदतन्त्रैकसुपतिः पुनस्त्वं निर्बन्धा अखिल पुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवशक्तिकामः क्षितिरधरविशीतकिरणः स्मरोऽहं सशेखरः
तदनु च परामारहरयः अमीरुल्लेखाभिः त्रिसुभिरवसानेषु घटिता भजन्ते वर्णास्ते तव जननि नामावयवताम् स्वरं योनिं लक्ष्मीं हृदयमिदमादौ तव मनो विहायैके नित्ये निरवधि महाभोगरसिका भजन्ति त्वां चिन्तामणि गुणनिमग्नाक्षवलया शिवाग्नौ जुह्वन्तः सुरविकृतधाराहुतिशतैः शरीरं त्वं शम्भो शशिमिरवक्षोरुहयुगम् तमात्मानं मन्ये भगवति नवात्मानमनघम् अतशेषशेषी जयमुभय साधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्संयोमत्वं मरुदसि मरुत्सारनिरसि तमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवैवति भावेन विवृशे तमाज्ञाचक्रस्तं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमళిतपार्श्वं परचिता यमाराध्यं भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति भालोकभुवने विशुद्धौ ते शुद्धा स्फटिकविशदं व्योमजनकम् शिवं सेवे देवी शिवसमानं व्यवसिताम् ययोकान्त्यायान्त्या शशिकिरणसारूप्यसरणे विधूतान्तध्वान्ता विलसति चकोरीव जगति कमलमकरन्दैकरसिकम् भजेऽहं सद्वन्द्वं किमपि महता मानसचरम् यदालापादस्रादसमुद्भुमितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमद्वयवय तव स्वाधिष्ठाने उतवहमधिष्ठाय निरतम् तमीरे संवर्तम् जननि महतीं तां च समयाम् यदा लोके लोकान् दहति महति क्रोधकलिते दयाधाया दृष्टि शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थि स्फुरणया पुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषम् तपस्यामं मेघं तमपि मणिपूरैकचरणं निषेवे वर्षं तम् हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयनिधिमुद्दिश्य दयया सनादाभ्यां जज्ञे जनक जननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितम् किरीटं ते हैमम् हिमगिरिसुते कीर्तयति यः समीरे यच्छाया चूर्णशबलं चन्द्रशकलम् धनुः सौनासीरम् किमति न निबध्नाति
दिशनाम् धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनम् घनस्निग्धश्लेक्ष्यम् चिकुरनिकुरुम्भं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन् मन्ये बलमधनवाटी विकपिनाम् तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाह स्रोतः सरणिरिव सीमान्तसरणिः वहन्ति सिन्दूरं प्रबलकबरी भारतिमिरा दिशामृन्दैर्वृन्दी कृतमिव नवीनार्ककिरणम् अराळै स्वाभाव्या अलिकलभस श्रीविरलकैः परितं ते वक्त्रम् परिहसति पङ्केरुहरुचिम् करस्मेरे यस्मिन् रसनरुचिकिञ्जल्करुचिरे सुगन्धो माद्यन्ति स्मरदहन चक्षुर्मधुरिहा ललाटं लावण्या द्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलम् विपर्यासन्न्यासा उभयमपि सम्भूय च मितः सुधालेपस्योतिः परिणमतिराकाहि मकरः ध्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिनि तदीये नेत्राभ्याम् मधुकररुचिभ्यामृतगुणम् धनुर्मन्ये सव्ये करकरगृहीतं रतिपते प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमध्यात्मकतया प्रियामां वामन्ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सभ्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्या कुवलैः कृपाधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगर विस्तार विजया ध्रुवं तन्नाम व्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमहरन्दैकरसिकम् कटाक्षव्याक्षेप भ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तो दृष्ट्वा तव नवरसा स्वादतरलौ असूया संसर्गा अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गाराधा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशचरिते विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजयनी सखीषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुड इव वक्ष्माणि ददति पुराम्बे दुश्चित्ता रसमरसविद्रावणफले इमे नेत्रे गोत्रा धरपतिकुलोत्तं सकलिके तवापर्णाकृष्टा स्मरसरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिगलितलीलाञ्जनतया विभाति त्वन्नेत्रा विनयमिदमीशा नदयते पुनः स्रष्टुं देवान्
गृहिण हरिरुद्रानुपरतान् रजस्तत्त्वं विग्रहमयि गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपति पराधीन हृदये दयामित्रैर्नैत्रे अरुणधवलश्यामरुचिभिः नदशोणो गङ्गा तपनतनयेति ध्रुवमयम् प्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् निमेषोन्मेषाभ्याम् प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधर राजन्यतनये पदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तवदृशः तमापन्ने कन्ये जवनयन पैशून्यचकिता निलीयन्ते तोये नियतमनिमेषा सपरिता इयं च श्रीबद्धस्य दपुटकवाटं कुवलयम् जहाति प्रत्यूषे निशि च विघटय्य प्रविशति वृषादागीयस्य दलदलितनीलोत्पलरुचा रवीयां संदीनं समय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिर्यथा वने वा हर्म्ये वा समकर निपातो हिमकरः अरालं ते पारि युगलमगराजन्यतनये न केषामाधत्ते कुसुमशरकोदण्डपुष्पम् शिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गव्यासङ्गो दिशति सरसं दालधिषणाम् पुरदण्डा भोगा प्रतिफलितताटङ्कयुगलम् चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथम् यमारोग्य गृह्य तव निरतमत्येन्दुचरणम् महावीरो मारः प्रमदपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौसलहरी विभक्त्या सर्वाणि श्रवणचुलुकाभ्यामविरलम् चमत्कारश्लाघा ఆత్మీయ గోదావరి ఛానల్ను సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి.